हरिः ओम श्री गुरुभ्यो नमः. These shlokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 30 श्लोका 3 तस्य अवधौ तस्यावधौ त्वयि निलीनमतेः अमुष्याः त्वयि नीलिनमतेरमुष्याः तस्यावधौ त्वयि नीलिनमतेरमुष्याः श्यामः चतुर्भुज वपुः स्वयम् आविरासीः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च ताम् इह भवत्तनयः भवेयम् नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मत् ईक्षणम् इति गोप्यं मदीक्षणमिति प्रलपन् अयासीः गोप्यं मदीक्षणमिति प्रलपन्नयासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपुः स्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयम् गोप्यं मदीक्षणमिति प्रलपन्नयासीः